श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। तृतीयः सर्गः। तृतीयः सर्गः। लङ्कादिदेवता विजयः। लङ्कादिदेवता विजयः। सलम्बशिखरे लम्बे। सलम्बशिखरे लम्बे। लम्बतो यदसन्निभे। लम्बतो यदसन्निभे। सलम्बशिखरे लम्बे। सलम्बशिखरे लम्बे। लम्बतो यदसन्निभे। लम्बतो यदसन्निभे। सत्त्वमास्थाय मेधावी। सत्त्वमास्थाय मेधावी। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। सत्त्वमास्थाय मेधावी। सत्त्वमास्थाय मेधावी। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे। सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः। निशिलङ्का महासत्त्वो। निशिलङ्का महासत्त्वो। विवेश कपिकुञ्जरः। विवेश कपिकुञ्जरः। निशिलङ्का महासत्त्वो। निशिलङ्का महासत्त्वो। विवेश कपिकुञ्जरः। विवेश कपिकुञ्जरः। रम्यकाननतो याढ्यां। रम्यकाननतो याढ्यां। पुरीं रावणपालितां। पुरीं रावणपालितां। रम्यकाननतो याढ्यां। रम्यकाननतो याढ्यां। पुरीं रावणपालितां। पुरीं रावणपालितां। निशिलङ्का महासत्त्वो विवेश कपिकुञ्जरः। रम्यकाननतो याढ्यां पुरीं रावणपालितां। शारदाम्बुदरप्रख्यैः। शारदाम्बुदरप्रख्यैः। भवनैरुपशोभितां। भवनैरुपशोभितां। शारदाम्बुदरप्रख्यैः। शारदाम्बुदरप्रख्यैः। भवनैरुपशोभितां। भवनैरुपशोभितां। सागरोपमनिर्घोषां। सागरोपमनिर्घोषां। सागरानिलसेवितां। सागरानिलसेवितां। सागरोपमनिर्घोषां। सागरोपमनिर्घोषां। सागरानिलसेवितां। सागरानिलसेवितां। शारदाम्बुदरप्रख्यैः भवनैरुपशोभितां। सागरोपमनिर्घोषां। सागरानिलसेवितां। सुपुष्टबलसंयुक्तां। सुपुष्टबलसंयुक्तां। यथैव विटपावतीं। यथैव विटपावतीं। सुपुष्टबलसंयुक्तां। सुपुष्टबलसंयुक्तां। यथैव विटपावतीं। यथैव विटपावतीं। चारुतोरणनिर्व्यूहां। चारुतोरणनिर्व्यूहां। पाण्डरद्वारतोरणां। पाण्डरद्वारतोरणां। चारुतोरणनिर्व्यूहां। चारुतोरणनिर्व्यूहां। पाण्डरद्वारतोरणां। पाण्डरद्वारतोरणां। सुपुष्टबलसंयुक्तां यथैव विटपावतीं। चारुतोरणनिर्व्यूहां। पाण्डरद्वारतोरणां। भुजगाचरितां गुप्तां। भुजगाचरितां गुप्तां। शुभां भोगवतीमिव। शुभां भोगवतीमिव। भुजगाचरितां गुप्तां। भुजगाचरितां गुप्तां। शुभां भोगवतीमिव। शुभां भोगवतीमिव। तां सविद्युद्घनाकीर्णां। तां सविद्युद्घनाकीर्णां। ज्योतिर्गणनिषेवितां। ज्योतिर्गणनिषेवितां। तां सविद्युद्घनाकीर्णां। तां सविद्युद्घनाकीर्णां। ज्योतिर्गणनिषेवितां। ज्योतिर्गणनिषेवितां। भुजगाचरितां गुप्तां। शुभां भोगवतीमिव। तां सविद्युद्घनाकीर्णां। ज्योतिर्गणनिषेवितां। मन्दमारुतसञ्चारां। मन्दमारुतसञ्चारां। यथा चाप्यमरावतीं। यथा चाप्यमरावतीं। मन्दमारुतसञ्चारां मन्दमारुतसञ्चारां यथा चाप्यमरावतीं यथा चाप्यमरावतीं शातकुम्भेन महता शातकुम्भेन महता प्राकारेणाभिसंवृतां प्राकारेणाभिसंवृतां शातकुम्भेन महता शातकुम्भेन महता प्राकारेणाभिसंवृतां प्राकारेणाभिसंवृतां मन्दमारुतसञ्चारां यथा चाप्यमरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिः किङ्किणीजालघोषाभिः पताकाभिरलङ्कृतां पताकाभिरलङ्कृतां किङ्किणीजालघोषाभिः किङ्किणीजालघोषाभिः पताकाभिरलङ्कृतां पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः आसाद्य सहसा हृष्टः प्राकारम् अभिपेदिवान् प्राकारम् अभिपेदिवान् आसाद्य सहसा हृष्टः आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् प्राकारम् अभिपेदिवान् किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारम् अभिपेदिवान् विस्मयाविष्टहृदयः विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः पुरीमालोक्य सर्वतः विस्मयाविष्टहृदयः विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैः जाम्बूनदमयैर्द्वारैः वैदूर्यकृतवेदिकैः वैदूर्यकृतवेदिकैः जाम्बूनदमयैर्द्वारैः जाम्बूनदमयैर्द्वारैः वैदूर्यकृतवेदिकैः वैदूर्यकृतवेदिकैः विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैः वैदूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिः वज्रस्फटिकमुक्ताभिः मणिकुट्टिमभूषितैः मणिकुट्टिमभूषितैः वज्रस्फटिकमुक्ताभिः वज्रस्फटिकमुक्ताभिः मणिकुट्टिमभूषितैः मणिकुट्टिमभूषितैः सप्तहाटकनिर्व्यूहैः सप्तहाटकनिर्व्यूहैः राजतामलपाण्डरैः राजतामलपाण्डरैः तप्तहाटकनिर्व्यूहैः तप्तहाटकनिर्व्यूहैः राजतामलपाण्डरैः राजतामलपाण्डरैः वज्रस्फटिकमुक्ताभिः मणिकुट्टिमभूषितैः तप्तहाटकनिर्व्यूहैः राजतामलपाण्डरैः वैडूर्यतलसोपानैः वैडूर्यतलसोपानैः स्फाटिकान्तरपांसुभिः स्फाटिकान्तरपांसुभिः वैडूर्यतलसोपानैः वैडूर्यतलसोपानैः स्फाटिकान्तरपांसुभिः स्फाटिकान्तरपांसुभिः चारुसञ्जवनोपेतैः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः खमिवोत्पतितैः शुभैः चारुसञ्जवनोपेतैः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः खमिवोत्पतितैः शुभैः वैडूर्यतलसोपानैः स्फाटिकान्तरपांसुभिः चारुसञ्जवनोपेतैः कमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्घुष्टैः क्रौञ्चबर्हिणसङ्घुष्टैः राजहंसनिषेवितैः राजहंसनिषेवितैः क्रौञ्चबर्हिणसङ्घुष्टैः। क्रौञ्चबर्हिणसङ्घुष्टै क्रौञ्चबर्हिणसङ्गुष्टै राजहंसनिषेवितैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम् सर्वतः प्रतिनादिताम् तूर्याभरणनिर्घोषैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम् सर्वतः प्रतिनादिताम् क्रौञ्चबर्हिणसङ्गुष्टैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम् वस्वोकसारा प्रतिमाम् वस्वोकसारा प्रतिमाम् समीक्ष्य नगरीं ततः समीक्ष्य नगरीं ततः वस्वोकसारा प्रतिमाम् वस्वोकसारा प्रतिमाम् समीक्ष्य नगरीं ततः समीक्ष्य नगरीं ततः खमिवोत्पतितां लङ्काम् खमिवोत्पतितां लङ्काम् जहर्ष हनुमान् कपिः जहर्ष हनुमान् कपिः खमिवोत्पतितां लङ्काम् खमिवोत्पतितां लङ्काम् जहर्ष हनुमान् कपिः जहर्ष हनुमान् कपिः वस्वोकसारा प्रतिमाम् समीक्ष्य नगरीं ततः खमिवोत्पतितां लङ्काम् जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं लङ्काम् तां समीक्ष्य पुरीं लङ्काम् राक्षसाधिपते शुभाम् राक्षसाधिपते शुभाम् तां समीक्ष्य पुरीं लङ्काम् तां समीक्ष्य पुरीं लङ्काम् राक्षसाधिपते शुभाम् राक्षसाधिपते शुभाम् अनुत्तमां वृद्धिमतीम् अनुत्तमां वृद्धिमतीम् चिन्तयामास वीर्यवान् चिन्तयामास वीर्यवान् अनुत्तमां वृद्धिमतीम् अनुत्तमां वृद्धिमतीम् चिन्तयामास वीर्यवान् चिन्तयामास वीर्यवान् तां समीक्ष्य पुरीं लङ्काम् राक्षसाधिपते शुभाम् अनुत्तमां वृद्धिमतीम् चिन्तयामास वीर्यवान् नेयमन्येन नगरी नेयमन्येन नगरी शक्या दर्शयितुं बलात् शक्या दर्शयितुं बलात् नेयमन्येन नगरी नेयमन्येन नगरी शक्या दर्शयितुं बलात् शक्या दर्शयितुं बलात् रक्षिता रावणबलैः रक्षिता रावणबलैः उद्यतायुधधारिभिः उद्यतायुधधारिभिः रक्षिता रावणबलैः रक्षिता रावणबलैः उद्यतायुधधारिभिः उद्यतायुधधारिभिः नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिता रावणबलैः उद्यतायुधधारिभिः कुमुदाङ्गदयोर्वापि कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः सुषेणस्य महाकपेः कुमुदाङ्गदयोर्वापि कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः सुषेणस्य महाकपेः प्रसिद्धेयं भवेद्भूमिः प्रसिद्धेयं भवेद्भूमिः मैन्दद्विविधयोरपि मैन्दद्विविधयोरपि प्रसिद्धेयं भवेद्भूमिः प्रसिद्धेयं भवेद्भूमिः मैन्दद्विविधयोरपि मैन्दद्विविधयोरपि कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद्भूमिः मैन्दद्विविधयोरपि विवस्वतस्तनूजस्य विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः हरेश्च कुशपर्वणः विवस्वतस्तनूजस्य विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः हरेश्च कुशपर्वणः। ऋक्षस्य केतुमालस्य। ऋक्षस्य केतुमालस्य। मम चैव गतिर्भवेत्। मम चैव गतिर्भवेत्। ऋक्षस्य केतुमालस्य। ऋक्षस्य केतुमालस्य। मम चैव गतिर्भवेत्। मम चैव गतिर्भवेत्। विवस्वतस्तनूजस्य हरेश कुशपर्वणः। ऋक्षस्य केतुमालस्य मम चैव गतिर्भवेत्। समीक्ष्य च महाबाहो। समीक्ष्य च महाबाहो। राघवस्य पराक्रमम्। राघवस्य पराक्रमम्। समीक्ष्य च महाबाहो। समीक्ष्य च महाबाहो। राघवस्य पराक्रमम्। राघवस्य पराक्रमम्। लक्ष्मणस्य च विक्रान्तम्। लक्ष्मणस्य च विक्रान्तम्। अभवत् प्रीतिमान् कपिः। अभवत् प्रीतिमान् कपिः। लक्ष्मणस्य च विक्रान्तम्। लक्ष्मणस्य च विक्रान्तम्। अभवत् प्रीतिमान् कपिः। अभवत् प्रीतिमान् कपिः। समीक्ष्य च महाबाहो राघवस्य पराक्रमम्। लक्ष्मणस्य च विक्रान्तम्। अभवत् प्रीतिमान् कपिः। तां रत्नवसनोपेतां। तां रत्नवसनोपेतां। गोष्ठाकारावतंसकां। गोष्ठाकारावतंसकां। तां रत्नवसनोपेतां। तां रत्नवसनोपेतां। गोष्ठाकारावतंसकां। गोष्ठाकारावतंसकां। यन्त्रागारस्तनीं वृद्धां। यन्त्रागारस्तनीं वृद्धां। प्रमदामिव भूषितां। प्रमदामिव भूषितां। यन्त्रागारस्तनीं वृद्धां। यन्त्रागारस्तनीं वृद्धां। प्रमदामिव भूषितां। प्रमदामिव भूषितां। तां रत्नवसनोपेतां गोष्ठागारावतंसकां। यन्त्रागारस्तनीं वृद्धां प्रमदामिव भूषितां। तां नष्टतिमिरां दीपैः। तां नष्टतिमिरां दीपैः। भास्वरैश्च महागृहैः। भास्वरैश्च महागृहैः। तां नष्टतिमिरां दीपैः। तां नष्टतिमिरां दीपैः। भास्वरैश्च महागृहैः। भास्वरैश्च महागृहैः। नगरीं राक्षसेन्द्रस्य। नगरीं राक्षसेन्द्रस्य। ददर्श स महाकपिः। ददर्श स महाकपिः। नगरीं राक्षसेन्द्रस्य। नगरीं राक्षसेन्द्रस्य। ददर्श स महाकपिः। ददर्श स महाकपिः। तां नष्टतिमिरां दीपैः भास्वरैश्च महागृहैः। नगरीं राक्षसेन्द्रस्य ददर्श स महाकपिः। अथ सा हरिशार्दूलम्। अथ सा हरिशार्दूलम्। प्रविशन्तं महाबलम्। प्रविशन्तं महाबलम्। अथ सा हरिशार्दूलम्। अथ सा हरिशार्दूलम्। प्रविशन्तं महाबलम्। प्रविशन्तं महाबलम्। नगरी स्वेन रूपेण। नगरी स्वेन रूपेण। ददर्श पवनात्मजम्। ददर्श पवनात्मजम्। नगरी स्वेन रूपेण। नगरी स्वेन रूपेण। ददर्श पवनात्मजम्। ददर्श पवनात्मजम्। अथ सा हरिशार्दूलम् प्रविशन्तं महाबलम्। नगरी स्वेन रूपेण ददर्श पवनात्मजम्। सा तं हरिवरं दृष्ट्वा। सा तं हरिवरं दृष्ट्वा। लङ्का रावणपालिता। लङ्का रावणपालिता। सा तं हरिवरं दृष्ट्वा। सा तं हरिवरं दृष्ट्वा। लङ्का रावणपालिता। लङ्का रावणपालिता। स्वयमेधोतिता तत्र। स्वयमेवोतिता तत्र। विकृताननदर्शना। विकृताननदर्शना। स्वयमेवोत्थिता तत्र। स्वयमेवोत्थिता तत्र। विकृताननदर्शना। विकृताननदर्शना। सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता। स्वयमेवोत्थिता तत्र विकृताननदर्शना। दुर्दर्शना। पुरस्तात् कपिवर्यस्य। पुरस्तात् कपिवर्यस्य। वायुसूनोरतिष्ठत। वायुसूनोरतिष्ठत। पुरस्तात् कपिवर्यस्य। पुरस्तात् कपिवर्यस्य। वायुसूनोरतिष्ठत। वायुसूनोरतिष्ठत। मुञ्चमाना महानादम्। मुञ्चमाना महानादम्। अब्रवीत् पवनात्मजम्। अब्रवीत् पवनात्मजम्। मुञ्चमाना महानादम्। मुञ्चमाना महानादम्। अब्रवीत् पवनात्मजम्। अब्रवीत् पवनात्मजम्। पुरस्तात् कपिवर्यस्य वायुसूनोरतिष्ठत। मुञ्चमाना महानादम् अब्रवीत् पवनात्मजम्। कस्त्वं केन च कार्येण। कस्त्वं केन च कार्येण। इह प्राप्तो वनालय। इह प्राप्तो वनालय। कस्त्वं केन च कार्येण। कस्त्वं केन च कार्येण। इह प्राप्तो वनालय। इह प्राप्तो वनालय। कथयस्वेह यत्तत्त्वं। कथयस्वेह यत्तत्त्वं। यावत् प्राणा धरन्ति ते। यावत् प्राणा धरन्ति ते। कथयस्वेह यत्तत्त्वं। कथयस्वेह यत्तत्त्वं। यावत् प्राणा धरन्ति ते। यावत् प्राणा धरन्ति ते। कस्त्वं केन च कार्येण इह प्राप्तो वनालय। कथयस्वेह यत्तत्त्वं यावत् प्राणा धरन्ति ते। न शक्या खल्वियं लङ्का। न शक्या खल्वियं लङ्का। प्रवेष्टुं वानरत्वया। प्रवेष्टुं वानरत्वया। न शक्या खल्वियं लङ्का। न शक्या खल्वियं लङ्का। प्रवेष्टुं वानरत्वया। प्रवेष्टुं वानरत्वया। रक्षिता रावणबलैः। रक्षिता रावणबलैः। अभिगुप्ता समन्ततः। अभिगुप्ता समन्ततः। रक्षिता रावणबलैः। रक्षिता रावणबलैः। अभिगुप्ता समन्ततः। अभिगुप्ता समन्ततः। न शक्या खल्वियं लङ्का प्रवेष्टुं वानरत्वया। रक्षिता रावणबलैः अभिगुप्ता समन्ततः। अथ ताम् अब्रवीद्वीरो। अथ ताम् अब्रवीद्वीरो। हनुमानग्रतस्थिताम्। हनुमानग्रतस्थिताम्। अथ ताम् अब्रवीद्वीरो। अथ ताम् अब्रवीद्वीरो। हनुमानग्रतस्थिताम्। हनुमानग्रतस्थिताम्। कथयिष्यामि ते तत्त्वम्। कथयिष्यामि ते तत्त्वम्। यन्मां त्वं परिपृच्छसि। यन्मां त्वं परिपृच्छसि। कथयिष्यामि ते तत्त्वम्। कथयिष्यामि ते तत्त्वम्। यन्मां त्वं परिपृच्छसि। यन्मां त्वं परिपृच्छसि। अथ ताम् अब्रवीद्वीरो हनुमानग्रतस्थिताम्। कथयिष्यामि ते तत्त्वम् यन्मां त्वं परिपृच्छसि। का त्वं विरूपनयना। का त्वं विरूपनयना। पुरद्वारे वतिष्ठसे। पुरद्वारे वतिष्ठसे। का त्वं विरूपनयना। का त्वं विरूपनयना। पुरद्वारे वतिष्ठसे। पुरद्वारे वतिष्ठसे। किमर्थं चापि मां रुद्ध्वा। किमर्थं चापि मां रुद्ध्वा। निर्भत्स्यसि दारुणा। निर्भत्स्यसि दारुणा। किमर्थं चापि मां रुद्ध्वा। किमर्थं चापि मां रुद्ध्वा। निर्भत्स्यसि दारुणा। निर्भत्स्यसि दारुणा। का त्वं विरूपनयना। पुरद्वारे वतिष्ठसे। किमर्थं चापि मां रुद्ध्वा। निर्भत्स्यसि दारुणा।